वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। मम नाम जयरामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठे व्याकरण विभागे आचार्योऽस्मि। सम्प्रति नवाह्निक महाभाष्यस्य सप्तमाह्निकस्य आरम्भः क्रियते। तत्र आद्यं सूत्रं भवति इग्यणः सम्प्रसारणम् इति। तत्सूत्रम् आश्रित्य अद्यतनपाठः प्रवर्तते। अद्यतनपाठे विचार्यमाणाः अंशाः सप्तमे आह्निके विचार्यमाणानि सूत्राणि यथा इग्यणसम्प्रसारणम्, आद्यन्तौटगितौ, मिदचोऽन्त्यात् परः इत्येवमादीनि सूत्राणि अस्मिन् आह्निके विचार्यमाणानि सन्ति। एवं संज्ञासूत्रस्वरूपम् यद्यपि अष्टाध्याय्याम् आद्यं सूत्रं भवति वृद्धिरादैच् इति, तत्सूत्रभाष्ये संज्ञासूत्रस्वरूपं सुष्ठु प्रदर्शितं तदेव प्रसंगादत्र किंचित् विव्रियते। एवं इग्यणः सम्प्रसारणम् इति सूत्रस्य स्थूलतः व्याख्यानं नाम पदच्छेदः, उदाहरणम् इत्यादिकं तत्र भवति। तदनु किं वाक्यस्य सम्प्रसारणसंज्ञा क्रियते वा? नाम इग्यणः इत्येतद्वाक्यं सम्प्रसारणसंज्ञं भवति इत्येवं वाक्यस्य सम्प्रसारणसंज्ञा वा उत वर्णस्य यणः स्थाने प्रयुज्यमानः यः इक् तस्य सम्प्रसारणसंज्ञा वा इति शङ्का। वाक्यसंज्ञापक्षे दूषणं तस्य दूषणस्य वारणम्, एवं वर्णसंज्ञापक्षेपि दूषणं तन्निवृत्तिः, पक्षद्वयस्यापि स्वीकारः इति सिद्धान्तः। अस्मिन् अवसरे यः शाटकदृष्टान्तः प्रदर्शितः तस्यापि अत्र किञ्चिदिव विचारः क्रियते। स्लैड् 2। पाणिनीये व्याकरणे वृद्ध्यादयः संज्ञाः प्रायः सप्ततेरपि अधिकाः सन्ति। एवं स्थिते वृद्धिरादैच् इति सूत्रे भाष्ये शङ्का कृता। संज्ञासूत्राणि यावन्ति सन्ति तत्र सर्वत्रापि एतेषु सूत्रेषु संज्ञाबोधकं पदं वर्तते इति कथनार्थम् अथ संज्ञा इत्येवं रीत्या कश्चन अधिकारः कर्तव्यः। तस्मिन् अधिकारे सर्वाणि संज्ञासूत्राणि कथनीयानि। तेन ज्ञायते ओ इमानि सर्वाण्यपि संज्ञासूत्राणि। कुतः इत्युक्ते अथ संज्ञा इत्यधिकारे पठितत्वात् इति। यथा उदाहरणार्थं स्त्रियाम् इति स्त्रीप्रत्ययप्रकरणे अधिकारसूत्रम्। अत एव अजाद्यतष्टाप् वृन्नेभ्यो ङीप् अन्यतोङेषु इत्येवमादिभिः सूत्रैः ये टाबादयः प्रत्ययाः विधीयन्ते तेषां टाबादीनां नवानां प्रत्ययानां स्त्रीप्रत्ययाः इति व्यवहारः। कुतः? स्त्रियाम् इत्यधिकारे पठितत्वात्। एवमेव कारके इत्यधिकारसूत्रम्। अत एव ध्रुवमपाये अपादानं स्वतन्त्रः कर्ता कर्तृस्थं कर्म इत्येवं अपादीनि यानि यानि सन्ति एतेषां सर्वेषामपि कारकत्वेन व्यवहारः अस्ति। कुतः? कारके इत्यधिकारे पठितत्वात्। तद्वत् संज्ञासूत्राणि यावन्ति सन्ति एतेषां संज्ञात्वबोधनाय ज्ञानाय अधसंज्ञा इत्यधिकारः वक्तव्यः इति संज्ञा कृता।
अन्यथा किं स्यात् इत्युक्ते दशदाडिमानि षडपूपाः इत्यादि यत् निरर्थकं वाक्यं वर्तते तद्वत् संज्ञासूत्राणामपि आनर्थक्यं स्यात् अतः अधसंज्ञा इति वक्तव्यम् इत्याक्षेपः। तत्र समाधानमुक्तं भोः अधसंज्ञा इति कथनस्य आवश्यकता नास्ति। कुतः इत्युक्ते आचार्याचारात् संज्ञा सिद्धिः इति। अत्र आचार्याणाम् इत्युक्ते पाणिन्याचार्याणाम् आचारात् इत्युक्ते व्यवहारात् वृद्ध्यादीनां संज्ञा इति ज्ञानम् अस्माकं सिद्ध्यत्येव। अत्र लौकिकः दृष्टान्तः वैदिकः दृष्टान्तश्च प्रोक्तः। कथम् इत्युक्ते जातस्य पुत्रस्य मातापितरौ नाम कुर्वाते देवदत्तः यज्ञदत्तः इति। मातापित्रोः उपचारात् व्यवहारात् लोकोऽपि तस्य शिशोः व्यवहारः अथवा तस्य पुरुषस्य व्यवहारः देवदत्तः यज्ञदत्तः इति भवति। न तु तत्र एकैकस्य सकाशे गत्वा अयं देवदत्तः अस्त्ययं यज्ञदत्तः इत्यस्य नोच्यते। नामकरणवेलायां यत् कृतं तेनैव व्यवहारः भवति। एवमेव वैदिकदृष्टान्तः यथा यज्ञप्रक्रियायां स्फ्यः यूपः चशालः इत्येवमाद्याः शब्दाः श्रूयन्ते। स्फ्यः नाम किम् इत्युक्ते खादिरं खड्गसदृशं यज्ञसाधनकाष्ठम्। स्फ्यः नाम काष्ठविशेषः। कीदृशोऽयं काष्ठविशेषः इत्युक्ते खदिरेण निर्मितः। अतः खादिरं खड्गसदृशं यज्ञसाधनकाष्ठं यद्वर्तते तस्य स्फ्यः इति व्यवहारः। एवं यूपः इति वर्तते। यूपः नाम तक्षणादिसंस्कृतं पशुनियोजनकाष्ठं। यागशालायां पशुबन्धनार्थं यत् काष्ठं तत्र स्थाप्यते तस्य काष्ठस्य यूपः इति संज्ञा। एवं चशालः। चशालो नाम यूपस्य अग्रे स्थाप्यमानं काष्ठं। यूपकाष्ठं यद्वर्तते तस्य अग्रे स्थाप्यमानस्य काष्ठविशेषस्य इयं संज्ञा। इत्येवं रीत्या वैदिकाः यूपः स्फ्यः चशालः इत्येवमाद्याः शब्दाः ये सन्ति तत्र वेदे एकत्र व्यवहारात् सर्वत्रापि व्यवहारः तथा अस्ति इति हेतोः वृद्धिरादैच् इत्यादिभिः सूत्रैः याः वृद्ध्यादयः संज्ञा विहिताः तासां विशिष्य ज्ञानार्थम् अधसंज्ञा इत्यधिकारस्य आवश्यकता नास्त्येव इति सिद्धान्तिनाम् आशयः। एतादृशेषु संज्ञासूत्रेषु अन्यतमं सूत्रं भवति इग्यणः सम्प्रसारणम् इति। वृद्धिसंज्ञायाः यथा वृद्धिरेचि इत्यत्र प्रयोजनमस्ति। अदेङ्गुणः इति सूत्रविहितगुणसंज्ञायाः आद्गुणः इत्यादिषु प्रयोजनमस्ति। तिंशित् सार्वधातुकम् इति सूत्रेण विहिता या सार्वधातुकसंज्ञा तस्याः सार्वधातुकार्धातुकयोः इत्यत्र प्रयोजनमस्ति। तद्वत् सम्प्रसारणसंज्ञा अनेन सूत्रेण या विधीयते अस्याः संज्ञायाः सम्प्रसारणाच्च सम्प्रसारणस्य इत्येवमादिषु सूत्रेषु अस्याः संज्ञायाः विनियोगः भवति। विधिसूत्रेषु विनियोगः भवति। अत्र इक् यणः सम्प्रसारणम् इति पदविभागः त्रिपदं सूत्रमिदम्। अत्र यणः इति स्थाने षष्ठी। इक् इति शब्देन प्रत्याहारः अनेन प्रत्याहारेण इ ऊ रू लु वर्णानां ग्रहणम्।
एवं यण् इति च प्रत्याहारः अनेन यावारल इत्येतेषां चतुर्णां वर्णानां ग्रहणं तथा च इमौ द्वौ प्रत्याहारौ अस्मिन् सूत्रे निर्दिष्टौ यणः नाम यावारल इत्येतेषां वर्णानां स्थाने प्रयुज्यमानः यः इक् ई ऊरुलु वर्णाः भवन्ति तेषां सम्प्रसारणसंज्ञा इति स्थूलतः सूत्रार्थः। अत्र उदाहरणमुक्तं यथा इयाज कथं नाम सम्प्रसारणस्य एकम् उदाहरणं यज देवपूजा संगतिकरणदानेषु इति धातुः तस्मात् धातोः परोक्षे लिट् इति सूत्रेण लिट् इकारडकार्य रणबन्धलोपे यज ल इत्यवस्थायां तिप्तस्धीत्यादिना सूत्रेण प्रथमपुरुष एकवचने तिप् आदेशे पकारस्य णबन्धलोपे यजति इत्यवस्थायां परस्मैपदानां नलदुसु स्थलदु सणल् वमाः इति सूत्रेण नल् आदेशः तत्र नकारलकार्यो रणबन्धलोपे यज अ इत्यवस्थायां लिडिधातो रणभ्यासस्य इति सूत्रेण यज धातोः द्वित्वे यज यज अ पूर्वोऽभ्यास इति सूत्रेण पूर्वखण्डस्य अभ्याससंज्ञा तेन हलादिशेष इति सूत्रेण जकारस्य लोपे लिट्यभ्यासस्योभयेषाम् इति सूत्रेण यकारस्य स्थाने अत्र सम्प्रसारणं नाम इग्गणसम्प्रसारणं सूत्रानुसारेण या इत्यस्य स्थाने यथासंख्यम् इ इत्यादेशः भवति सम्प्रति या इत्यत्र अभ्यासे द्वौ वर्णौ स्तः यु अ इति केवलं यु इति हल्मात्रस्य स्थाने इकारः आगतः इ आ इति स्थिते सम्प्रसारणाच्च इति सूत्रेण सम्प्रसारणात् अचुपरे पूर्वरूपम् एकादेशः स्यात् इति इकार अकारयोः पूर्वरूपे इकारे इ यज आ इत्यवस्थायाम् अत उपधायाः इति सूत्रेण यकारोत्तरवर्तिनः अकारस्य उपधा वृद्धौ अर्थात् अकारस्य वृद्धौ आकारे इयाज अ इयाज इति सिद्ध्यति। एतावता किं जातम् इयाज इत्यत्र यः इकारः श्रूयते अभ्यासे अयं सम्प्रसारणसंज्ञकः कथमित्युक्ते यकारस्य स्थाने प्रवृत्तत्वात् इत्येवं रीत्या अत्र उदाहरणं वक्तुं शक्यते। तदनन्तरं किमियं वाक्यस्य सम्प्रसारणसंज्ञा विधीयते इग्यणः इत्येतद्वाक्यं सम्प्रसारणसंज्ञं भवति इति आहोस्विद् वर्णस्य इक् यः यणः स्थाने सः सम्प्रसारणसंज्ञं भवति इत्येवम् अत्र किं वाक्यस्य सम्प्रसारणसंज्ञा विधीयते उत वर्णस्य इति। कथं पक्षद्वयस्य प्राप्तिः इत्युक्ते श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रम्। अत्र श्यङ् इति यः प्रत्ययः तत्र विद्यमानस्य यकारस्य स्थाने सम्प्रसारणं भवति पुत्रशब्दे परे पदशब्दे च परे यथा कौमुदगन्धी पुत्रः कौमुदगन्धी पतिः इति। अत्र अस्मिन् सूत्रे नाम श्यङः सम्प्रसारणपुत्रपत्योस्तत्पुरुषे इत्येवमादिषु सूत्रेषु सम्प्रसारणम् इति प्रथमा विभक्त्यन्ते निर्देशः अस्ति इति हेतोः वाक्यस्य संज्ञा इति पक्षस्य प्राप्तिः। एवं स्थिते सम्प्रसारणाच्च सम्प्रसारणस्य इत्येवमादिषु सूत्रेषु तद्भिन्नतया निर्देशः अस्ति। तद्भिन्नतया नाम प्रथमा विभक्त्यन्त भिन्नतया यथा सम्प्रसारणाच्च इति सूत्रे सम्प्रसारणात् इति पञ्चम्यन्तम् सम्प्रसारणस्य इति सूत्रे सम्प्रसारणस्य इति षष्ठ्यन्तम्। अतः इतर विभक्त्यन्तैः अत्र पदानि श्रूयन्ते इति हेतोः वर्णस्य संज्ञा इत्येवं रीत्या प्रथमा विभक्त्यन्ते निर्देशेन वाक्यस्य संज्ञा इति एवं तदितर विभक्ति निर्देशेन वर्णस्य संज्ञा इत्येवं पक्षद्वयस्य संभवः अस्ति इति। वाक्यस्य संज्ञा कथं भवति इति चेत् अस्मिन् सूत्रे नवेति विभाषा इति सूत्रात् इति शब्दः अनुवर्तते।
नाम इग्यणः सम्प्रसारणम् इति प्रकृतसूत्रे इति शब्दस्य अनुवृत्ति। तेन इति शब्दस्य अयं स्वभावः यथा यस्मात् शब्दात् परम् इति शब्दः प्रयुज्यते तेन तदर्थः ग्रहीतव्यः इति। अतएव नवेति विभाषा इति सूत्रेपि वा शब्दार्थः विकल्पः इत्येवं वा शब्दार्थः विकल्पः एवं रीत्या तत्र उक्तं। न शब्दार्थः निषेधः। तथा च नवेति इति सूत्रे न वा इति पदद्वयानन्तरम् इति शब्दः श्रूयते। नाम नेति इत्युक्ते न शब्दार्थः निषेधः, वा इति वेति इत्युक्ते वा शब्दार्थः विकल्पश्च विभाषासंज्ञकौ भवति। तद्रीत्या प्रकृते सूत्रेपि वाक्य इति शब्देन वाक्यार्थस्य ग्रहणं। प्रकृतसूत्रे नाम पुनः अत्रैव इग्गणसम्प्रसारणसूत्रे भवति इति पदस्य अध्याहारः क्रियते। एतावता किं जातं, सूत्रे श्रूयमाणानि त्रीणि पदानि सन्ति। इति शब्दस्य अनुवृत्तिः स्वीकृता तेन वाक्यार्थः इत्यर्थः लब्धः। भवति इति पदस्य अध्याहारश्च तेन अयमर्थो लभ्यते। इक् यणः भवति इति यः वाक्यार्थः तस्य वाक्यार्थस्य इयं संज्ञा। अत्र वाक्यार्थ इग् भवनं वाक्यार्थः, यणः स्थाने इग् भवनं वाक्यार्थः। इत्येवं वाक्यस्य संज्ञा इति पक्षस्य सिद्धौ प्रक्रिया एवमस्ति। वर्णस्य संज्ञा तत् कथम् इत्युक्ते यणः इति वर्तते। यण् नाम वर्णाः य वाराल, एवम् इक् नाम ई ऊरुलु। अतः यवरलानां स्थाने यः इक् ई ऊरुलु तेषां वर्णानां संप्रसारण संज्ञा इति। अतः अत्र पक्षद्वयस्यापि संभवः अस्ति इति हेतोः इयं शङ्का युज्यते एव। किमियं संप्रसारण संज्ञा वाक्यस्य भवति उत वर्णस्य इति या शङ्का यः आक्षेपः सः युज्यते एव। तत्र वाक्यसंज्ञापक्षं स्वीकुर्मः इत्युक्ते तत्र दोषः उक्तः। संप्रसारणसंज्ञायां वाक्यस्य चेत् वर्णविधिर्न सिद्ध्यति। संप्रसारणात् परः पूर्वो भवति इति, संप्रसारणस्य दीर्घः भवति इति न हि वाक्यस्य संप्रसारणसंज्ञायाम् एष निर्देशः उपपद्यते, नाप्येतयोः कार्ययोः संभवो अस्ति इति वाक्यसंज्ञापक्षे भाष्ये दोषः प्रदर्शितः। अस्य दूषणस्य आशयः कः इति चेत् वाक्यस्य संज्ञा चेत् नाम इग्यणः स्थाने भवतीति यो वाक्यार्थः तस्य संप्रसारणसंज्ञा भवतीति उच्यते चेत् वर्णविधिः नाम वर्णाश्रयः विधिः नाम वर्णाश्रयविधिर्नाम संप्रसारणाच्च इति सूत्रेण पूर्वरूपं न सिद्ध्यति। कथं? यूनः इति वर्तते। अत्र युवन् शब्दात् द्वितीया भक्ति बहुवचने शस् प्रत्यये शकारस्य अनुबन्धलोपे युवन् अस् इति स्थिते श्वयुवमघोनाम् अतद्धिते इति सूत्रेण युवन् इत्यत्र यः वकारः तस्य स्थाने संप्रसारणे वकारोत्तरवर्ती यः अकारः इदानीम् उकार नाम संप्रसारणसंज्ञकः यः उकारः तदुत्तरवर्ती च यः अकारः अनयोर्द्वयोः संप्रसारणे कृते युवन् युन् इति जातं दीर्घे च यूनः इति सिद्ध्यति। एवं कौमुदगन्धी पुत्रः अत्र वस्तुतः कौमुदगन्ध्या इति श्यङ् शङ् संप्रसारणमिति सूत्रेण संप्रसारणे कृते संप्रसारणस्य इति सूत्रेण यत्र यकारस्य स्थाने यः संप्रसारणम् इकारः जातः तस्य दीर्घे कृते कौमुदगन्धी इति ईकारः भवति इति। इदमुभयमपि
वर्णनिमित्तकं कार्यं नाम वर्णाश्रयकार्यं किं सम्प्रसारणाच्चिति सूत्रेण विधीयमानं पूर्वरूपम् एवं अत्र सम्प्रसारणस्य इति सूत्रेण विधीयमानः दीर्घश्च पूर्वरूपं दीर्घस्य इति उभयमपि वर्णकार्यं वाक्यस्य संज्ञायां स्वीक्रियमाणायां सम्प्रसारणाच्च सम्प्रसारणस्य इत्येष निर्देशः नोपपद्यते वाक्यार्थेन इत्युक्ते पूर्वमुक्तं भवति इति अतः वाक्यार्थेन इत्युक्ते क्रियारूपेण कथं तत्र उक्तं यणः स्थाने इक् भवनं भवनं नाम क्रिया वर्ण नाम क्रियारूपेण वाक्यार्थेन इत्युक्ते क्रियारूपेण वर्णानां पौर्वापर्या सम्भवात् अतः वाक्यसंज्ञापक्षः न युज्यते एव इति भाष्यकाराणाम् आशयः भवतु तर्हि वर्णसंज्ञापक्षं स्वीकुर्मः इति चेत् वर्णसंज्ञा चेत् निर्वृत्तिर्न सिद्ध्यति शङः सम्प्रसारणम् इति स एव तावदिह दुर्लभः यस्य संज्ञा क्रियते अथापि कथञ्चित् लभ्येत केनासौ यणः स्थाने स्यात् अनेन हि असौ व्यवस्थाप्यते तत् इतरेतराश्रयं भवति इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते इति वर्णसंज्ञापक्षेपि दोषः उक्तः वाक्यसंज्ञापक्षे दोषः आयाति इति हेतोः यदि वर्णसंज्ञापक्षम् अभ्युपगच्छामः इति वदामः तत्रापि दोषः अस्ति इदानीम् अत्र भाष्यकाराणाम् आशयः एवं रीत्या अस्ति नंबर 8 पूर्वरूपं न सिद्ध्यति इत्यादि दोषः वर्णसंज्ञापक्षे वार्यते कुतः इत्युक्ते पूर्वरूपं वर्णस्यैव दीर्घ वर्णस्यैव अतः वर्णसंज्ञापक्षे दोषः नास्ति किन्तु निर्वृत्तिः निर्वृत्तिर्नाम विधानं कस्य विधानं प्रकृते सम्प्रसारणविधानं न सिद्ध्यति कुतः इत्युक्ते श्यङः इत्यादौ सूत्रे इक् दुर्लभः यस्य इयं संज्ञा क्रियते नाम शङः सम्प्रसारणम् इति सूत्रे शङः इति यकारः श्रूयते इक् तु तत्र नास्ति यस्य इकः तत्र सम्प्रसारणसंज्ञा क्रियते सः इक् अत्र नोपलभ्यते भवतु भोः लोके इतरत्र यथा यजधातोः इष्टः इति रूपं भवति कथं यजधातुः निष्ठा इति सूत्रेण क्तप्रत्ययः तत्र वचिस्वपि यजादीनां किति इति सूत्रेण यकारस्य स्थाने सम्प्रसारणे इकारे पुनः सम्प्रसारणसूत्रेण पूर्वरूपे इजुत इति स्थिते व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशांशः इत्येवं जकारस्थाने शकारे इषु ताष्टुनाष्टु इति ष्टुत्वे टकारे इष्टः इत्येवं यकारस्थानिकः इक् अस्ति किल इति कथञ्चित् वक्तुं शक्यते किन्तु सर्वत्रापि ई ऊरुलु वर्णाः इत्युक्ते यवरलानां स्थाने एव भवन्ति इति नास्ति नियमः कुतः इत्युक्ते सितम् इति रूपं वर्तते दन्त्यसकारः सितम् इति रूपं तत्र इकारः यः वर्तते अयं तु न यकारस्थानिकः कथं तत्र प्रक्रिया एवमस्ति सितम् इत्यत्र शोन्तकर्मणि इति धातुः तत्र शो इत्यत्र यः शकारः वर्तते तस्य शकारस्य स्थाने धात्वादेशः सो इति जातम् तदनन्तरम् आदेश उपदेशे अशिति इति सूत्रेण ओकारस्य स्थाने आत्वं क्रियते सा इति इदानीं निष्ठा इति सूत्रेण क्तप्रत्यये कृते सा त द्यति स्यति मास्थामित्तिकिति इति सूत्रं तेन सूत्रेण सा इत्यत्र यः आकारः तस्य स्थाने इकारादेशे कृते सि त सित सुप्रत्यय अमादेशे पूर्वेजि सितम् इति अत्र पश्यामः सितम् इत्यत्र इकारः श्रूयते किन्तु अयम् इकारः न यकारस्थानिकः अतः यत्र यत्र ईवुरुलु वर्णाः श्रूयन्ते ते सर्वेपि यण् स्थानिकाः इति वक्तुं न शक्यते इति हेतोः दोषः तदवस्थः एवं स्थिते भाष्ये केन इति वर्तते
केनासौ इति केन इत्युक्ते केन प्रमाणेन इत्यर्थः असौ नाम इक् इत्यर्थः अनेन हि इत्युक्ते संज्ञासूत्रेणैव हि व्यवस्थाप्यते इति सितमित्यादौ इक् न यणस्थानिकः अतः तत्त्वं शास्त्रसमधिगम्यं नाम यणस्थानिकम् इक्त्वन्नाम यथा कथञ्चित् वक्तुं न शक्यते किं तर्हि संप्रसारणसंज्ञासूत्रद्वारा एव ज्ञातव्यं भवति अतः शास्त्रसमधिगम्यं शास्त्रसमधिगम्यत्वे च इतरेतराश्रयः दोषः वृद्धिसूत्रे भाष्ये इतरेतराश्रयदोषविषये प्रस्तुतं यथा सताम् आदैचां वृद्धिसंज्ञया भवितव्यं संज्ञया च आदैचः भाव्यन्ते तत् इतरेतराश्रयं भवति इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते यथा नौः नाविबद्धा न इतरेतरत्राणाय भवति इत्युक्तम् कोऽर्थः आकार ऐकार औकार ये सन्ति तेषां स्थितानाम् अथवा सतां वृद्धिसंज्ञा इति एका रीतिः न तथा वृद्धि संज्ञया आकारैकारौकाराणां ज्ञानं भवति इत्येवं संज्ञया आकारैकारौकाराः भाव्यन्ते आकारैकारौकारैः संज्ञा भाव्यते इत्येवम् इतरेतराश्रयदोषः अस्ति यथा कर्णधारितं नौद्वयं मिथः अर्थात् सम्बद्धं परतीरप्रापणाय न समर्थं भवति नाम अन्यस्मिन् तीरे गन्तुं यथा इदं नौद्वयमपि परस्परं न समर्थं भवति तद्वत् प्रकृतेऽपि इतरेतराश्रयरूपदोषः आयाति वर्णसंज्ञापक्षे इति एतावत् वाक्यसंज्ञापक्षेऽपि दोषः उक्तः वर्णसंज्ञापक्षेऽपि दोषः उक्तः तदानीं भाष्यकारैः समाधानमुक्तं भोः उभयमपि अस्ति अर्थात् पक्षद्वयमपि अस्ति वाक्यसंज्ञापक्षोऽप्यस्ति वर्णसंज्ञापक्षोऽप्यस्ति कथम् इत्युक्ते विभक्तिविशेषनिर्देशस्तु ज्ञापकः उभयसंज्ञात्वस्य इति यदयं विभक्तिविशेषैः निर्देशं करोति यतु यस्माद्धेतोः अयं भगवान् पाणिनिः विभक्तिविशेषैः इत्युक्ते तत्तद्विभक्तिभिः नाम भिन्न भिन्न विभक्तिभिः निर्देशं करोति कथं संप्रसारणाचीतसूत्रे संप्रसारणात् परः पूर्वो भवति न पूर्वरूपं भवति संप्रसारणस्य दीर्घो भवति शङः संप्रसारणं भवति अत्र पूर्वमिदमुक्तमेव नाम संप्रसारणाचीतसूत्रे संप्रसारणात् पञ्चम्यन्तं संप्रसारणस्य सूत्रे षष्ठ्यन्तं शङः संप्रसारणमिति सूत्रे प्रथमान्तम् अतः भिन्न भिन्न विभक्तिभिः निर्देशात् ज्ञायते उभयसंज्ञात्वं तेन ज्ञायते उभयोः संज्ञा भवति इति यत्तावदाः तत्र पुनः विवरणं दीयते संप्रसारणात् परः पूर्वो भवति संप्रसारणस्य दीर्घो भवति तेन ज्ञायते वर्णस्य संज्ञा इति यदपि आह शङः संप्रसारणमिति तेन ज्ञायते वाक्यस्य संज्ञा भवति इति अतः पक्षद्वयमपि अत्र स्वीकर्तुं शक्यते एव इति भाष्यकाराणाम् आशयः एतावत् सप्रमाणमिदं प्रदर्शितं पक्षद्वयमपि स्वीकर्तुं शक्यते अथवा पुनरस्तु वाक्यस्यैव यो दोषः भवता प्रदर्शितः सः अस्माभिः अनायासेन वार्यते एव पक्षद्वयमपि अस्ति तत्र नास्ति शङ्का वाक्यसंज्ञापक्षोऽप्यस्ति वर्णसंज्ञापक्षोऽप्यस्ति किन्तु भवता वाक्यसंज्ञापक्षे यो दोषः प्रदर्शितः सः वार्यते ननु चोक्तं संप्रसारणसंज्ञायां वाक्यस्य चेत् वर्णविधिः न सिद्ध्यति इति चेत् नैष दोषः अत्र कश्चन लौकिकदृष्टान्तः उक्तः यथा काकात् जातः काकः श्येनात् जातः श्येनः एवं संप्रसारणात् जातं संप्रसारणम् इति यत्तत्
సంప్రసారణాత్ జాతం సంప్రసారణం ఇతి తస్మాత్ పరః పూర్వో భవతి తస్య దీర్ఘో భవతి ఇది భాష్యకారాణం పంక్తి. అత్ర అయమాశయః పూర్వం పక్షద్వయమపి స్వీకృతం. నామ వాక్యసంజ్ఞాపక్షः వర్ణసంజ్ఞాపక్షశ్చ సంప్రతి వాక్యస్యైవ సంజ్ఞా ఇది భాష్యపంక్తిభిः प्रतिपाद्यते. यूनः इत्यत्र पूर्वरूपं क्रियते. कौमुदगन्धी पुत्रः इत्यत्र च दीर्घः क्रियते. अनापत्तिरिति दोषः. नाम पूर्वरूपस्य दीर्घस्य च अनापत्तिः इति दोषः प्रागुक्तः वाक्यसंज्ञापक्षे इति चेत् स दोषः सम्प्रति लौकिकदृष्टान्तेन वारितः. यथा कश्चन पक्षिविशेषः अस्ति, सः काकः इति पूर्वं न ज्ञायते, अनन्तरं क्रमेण ज्ञातम् अयं काकात् जातः इति. अतः तस्मिन् पूर्वं काकत्वम् अज्ञातं चेदपि तत्र काकात् जातत्वेन शिशौ अपि काकः इति व्यवहारः अस्ति. तस्मात् जातत्वेन अवगते सति तच्छब्दप्रयोगः इत्युक्ते मातरि यत् काकत्वं वर्तते तत् काकत्वं शिशावपि काक इति व्यवहारः अस्ति इति यथा भवति तद्वत् अत्रापि संप्रसारणात् जातत्वात् वर्णोऽपि संप्रसारणसंज्ञां लभते इत्यत्र नास्ति शंका. नंबर 12 अथवा दृश्यन्ते हि वाक्येषु वाक्यैकदेशान् प्रयुञ्जानाः पदेषु पदैकदेशान् वाक्येषु तावत् वाक्यैकदेशान् प्रविश पिण्डीं प्रविश तर्पणम् इति. एतेषाम् अर्थः विवरिष्यते. पदेषु पदैकदेशान् देवदत्तः दत्तः सत्यभामा भामा इति. एवं इह अपि संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य इत्येतस्य वाक्यस्य अर्थे संप्रसारणात् संप्रसारणस्य इत्येष वाक्यैकदेशः प्रयुज्यते. तेन निर्वृत्तस्य विधिं विज्ञास्यामः संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य इति. अस्य आशयः एवं भवति. स्वार्थबोधनाय लोके वाक्यं प्रयुज्यते. चैत्रः गृहं गच्छति इत्यादिकं वाक्यं किमर्थं प्रयुज्यते इत्युक्ते श्रोतायः वर्तते सः वक्तुः आशयं जानातु इति धिया स्वार्थबोधनाय वाक्यं प्रयुज्यते. क्वचित् तु सम्पूर्णे वाक्ये प्रयोक्तव्ये तस्य वाक्यस्य एकदेशः एव प्रयुज्यते. अथापि बोधो जायते. यथा प्रविश पिण्डीम् इति वाक्यम्. अस्मिन् वाक्ये पदद्वयम्. प्रवेशनक्रिया योग्यं कर्म आक्षेपति. प्रविश इत्युक्ते झटिति किम् इति. अतः प्रवेशनक्रिया तस्याः क्रियायाः योग्यं कर्म आक्षेपति. एवं पिण्डीम् इत्युक्ते पिण्डीम् अनन्तरं किं का क्रिया वर्तते. अतः पिण्डीम् इति यत् कर्म तत् कर्म योग्यां क्रियाम् आक्षेपत् भक्षणक्रियां बोधयति इति. नाम प्रविशपिण्डीम् इति सम्पूर्णे वाक्ये प्रयोक्तव्ये प्रविश इत्युक्तेपि तद्वाक्यार्थः प्रकरणः ज्ञायते. एवं पिण्डीम् इत्युक्तेपि प्रविश इति पदस्य अभावेपि वाक्यैकदेशेऽपि तदर्थः ज्ञायते. एवमेव प्रविश तर्पणम् इति. गङ्गायां प्रविश इत्युक्ते गङ्गायां तर्पणं कुरु इत्यर्थः. अत्रापि प्रविश तर्पणम् इत्यर्थः तर्पणम् इत्युक्तेव अथवा केवलं प्रविश इत्युक्तेव. नाम सम्पूर्णे वाक्ये प्रयोक्तव्ये वाक्यस्य एकदेशस्य प्रयोगेणापि अर्थबोधो जायते इति वाक्यैकदेशस्य इदम् उदाहरणम्. एवं पदैकदेशस्य उदाहरणं भवति सत्यभामा सत्यभामा इति. वस्तुतः
तस्याः स्त्रियाः नाम भवति सत्यभामा इति। अत्र पदद्वयं सत्य इत्येकं पदं भामा इत्यपरपदं। सत्या इत्युक्तेपि सत्यभामा इत्येव अर्थः प्रतीयते। भामा इत्युक्तेपि सत्यभामा इत्येव अर्थः ज्ञायते। एवं देवदत्तः इति कश्चन पुरुषः, तत्र देवः इत्युक्तेपि देवदत्त एव बोध्यते, दत्तः इत्युक्तेपि स एव बोध्यते। अतः पदैकदेशः एवम् अस्ति। एवम् अत्रापि सम्प्रसारणनिर्वृत्तात् सम्प्रसारणनिर्वृत्तस्य इति वाक्यं। तत्र एकदेशः नाम सम्प्रसारणनिर्वृत्तात् इति वक्तव्ये केवलं सम्प्रसारणात् तावतापि बोधो जायते। एवं सम्प्रसारणनिर्वृत्तस्य इति वक्तव्ये केवलं तत्र उच्यते सम्प्रसारणस्य इति, तावतापि बोधः जायते एव। अतः अत्र वाक्यैकदेशेन पदैकदेशेन न्यायेन च समाधानं वक्तुं शक्यते इति। पूर्वं काकदृष्टान्तः उक्त, इदानीं वाक्यैकदेशन्यायः पदैकदेशन्यायश्च स्वीकृतः। अतः वाक्यस्य संज्ञापक्षे दोषः नास्ति इति कथनार्थमिदम्। अनन्तरं वाक्यसंज्ञापक्षे अन्यदपि प्रमाण, अथवा आह अयं सम्प्रसारणात् परः पूर्वो भवति, सम्प्रसारणस्य दीर्घो भवति इति। न च वाक्यस्य सम्प्रसारणसंज्ञायाम् एष निर्देशः उपपन्नः, नापि एतयोः कार्ययोः सम्भवोऽस्ति, तत्र वचनात् भविष्यति इति भाष्यकाराणां पङ्क्तिः। अत्र भाष्यार्थस्य विवरणम् एवं भवति, ब्राह्मणशतं भोज्यताम् इति वाक्यम्। वाक्यस्य श्रवणादेव ब्राह्मणशतं भोज्यताम् इत्युक्ते शतत्वसङ्ख्यायाः भोजनयोग्यता तत्र नैव भवति, संख्या आगत्य न भुङ्क्ते। अतः सामर्थ्यात् संख्येयाः ब्राह्मणाः तत्र भोज्यन्ते, नाम शतत्वसंख्यया संख्येयाः ये ब्राह्मणाः ते तत्र भोज्यन्ते। संख्यायाः भोजना संभवात् तद्विशेषणानां ब्राह्मणानां यथा अन्वयः भोजनक्रियां तद्वत् इज्ञणः इत्यस्य वाक्यस्य संज्ञायाम् उपस्थितौ दीर्घादिकार्य असंभवात् यणः विशेषणं यः इक् तस्यैव दीर्घः भवति, तस्यैव पूर्वरूपं भवति इति तत्कार्यं पर्यवस्यति। अत्र पुनः कैयटे दृष्टान्तः, यथा कैयटे उद्योतेव पितृनाम्ना संकल्पितं द्रव्यं तस्य अयोग्यत्वे तत्पुत्राय समर्प्यते इति। नाम द्रव्यमेकं स्वीकृतम्, इदं द्रव्यम् अमुकस्य भवतु इति, किन्तु अमुकः इत्युक्ते कश्चन देवदत्तः इति, सः तत्र नास्ति इति चेत् तदानीं किं क्रियते? पितृनाम्ना संकल्पितं द्रव्यं तस्य अयोग्यत्वेन तस्य अभावे तत् केनचित् कारणेन अयोग्यत्वेन तत्पुत्राय समर्प्यते। तद्वत् अत्रापि व्यवहारः। एतावता त्रिभिः प्रमाणैः वाक्यस्य सम्प्रसारणसंज्ञापक्षः समर्थितः। एवं स्थिते वर्णसंज्ञापक्षनिरूपणम् अथवा पुनरस्तु वर्णस्य ननु चोक्तं वर्णसंज्ञा चेत् निर्वृत्तिः नैष दोषः इतरेतराश्रयमात्रमेतच्चोदितं सर्वाणि च इतरेतराश्रयकार्याणि एकत्वेन परिहृतानि सिद्धन्तु नित्यशब्दत्वात् इति। एतावत् वाक्यसंज्ञापक्षस्तु त्रिभिः चतुर्भिर्वा प्रमाणे अङ्गीकृतः। इदानीं वर्णसंज्ञापक्षोऽपि न दुष्टः निर्दुष्टः एव इति। अथवा पुनरस्तु वर्णस्य इति। अत्र आशयः कः? वाक्यस्य संज्ञापक्षः निर्दुष्टः इति निरूपितमेतावता सम्प्रति वर्णसंज्ञापक्षस्यापि निर्दिष्टत्वं व्यवस्थाप्यते। पूर्वं वर्णसंज्ञापक्षे भवद्भिः किमुक्तम् इत्युक्ते अन्योन्याश्रयदोषः इति। सः न नित्याः शब्दाः यण् स्थानिकानाम् इकां
संप्रसारण संज्ञा विधीयते न हि संज्ञया यणां स्थाने इकः भाव्यन्ते भगवता पाणिना संप्रसारण संज्ञा कृता इति हेतोः अनया संज्ञया इकः न भाव्यन्ते किन्तु यणः स्थिताः एव तेषां यणां स्थाने इकः अपि स्थिताः एव एतावत् यण् स्थानिकानाम् इकां संप्रसारण संज्ञा विधीयते न हि संप्रसारण संज्ञया इकः भाव्यन्ते वृद्धिरादैच् इति सूत्रे भाष्येऽपि स्पष्टमिदम् अतः अत्र नाम शब्दस्य नित्यत्वाश्रयेण अयं दोषः परिहृतः अन्योन्याश्रयरूपः दोषः अत्र नायात्येव तदुक्तं नेदं तुल्यम् इतरेतराश्रयैः न हि तत्र किञ्चिदुच्यते अस्य स्थाने ये आकारैकारौकारा भाव्यन्ते ते वृद्धिसंज्ञा भवन्ति इति इह पुनरुच्यते यः यणः स्थाने वर्णः सः संप्रसारणसंज्ञो भवति इति भोः उभयत्र भेदः अस्ति तत्र वृद्धिरादैच् इत्यादौ केवलम् आकार ऐकार औकाराः ये सन्ति तेषां वृद्धिसंज्ञा इति अत्र तथा नास्ति य व र ल इति चतुर्णां वर्णानां स्थाने ये नूतनाः इ ऊर्लु इति विधीयन्ते तेषां संप्रसारण संज्ञा इति एतद् उभयोः भेदः अस्ति तत्र केवलम् एतावदेव उक्तम् आकारः ऐकारः औकारः एतेषां वृद्धिसंज्ञा तावदेव अत्र तथा नास्ति यवर्ल इत्येतेषां स्थाने ये इ ऊर्लु विधीयन्ते तेषां संप्रसारण संज्ञा भवति इति अनन्तरं स्थितम् इत्यादौ यण् स्थानिकः इक् नास्ति इति पूर्वमुक्तम् अतः अन्यैः इतरेतराश्रयैः न तुल्यः यम् इतरेतराश्रयः यतः तत्र इत्युक्ते वृद्धिरादैच् इत्यादौ अमुकस्य अकारादिवर्णस्य स्थाने ये आकारादयः विधीयन्ते ते वृद्धिसंज्ञाका भवन्ति इति नोच्यते अत्र पुनः नाम इग्गणसंप्रसारण सूत्रे तु यण् स्थानिकस्य इकः संज्ञा विधीयते इति उच्यते इति उभयोः इतरेतराश्रयोः अस्ति महदन्तरम् इति अत्र शाटकदृष्टान्तः इति कश्चन दृष्टान्तः दत्तः कथम् इति चेत् एवं तर्हि भवदुक्तं सत्यम् इत्यङ्गीकुर्मः नाम वृद्धिरादैच् इत्यादौ विद्यमानः इतरेतराश्रयदोषः अन्यः प्रकृतसूत्रे विद्यमानः इतरेतराश्रयदोषः अन्यः एवं तर्हि तथा चेत् दोषः अस्ति इति उच्यते चेत् भाविनी इयं संज्ञा विधीयते तद् यथा कश्चित् नाम देवदत्तः कञ्चित् तन्तुवायम् एकः तन्तुवायः अस्ति तम् आहा तं प्रति वदति अस्य सूत्रस्य शाटकं वया इति नाम कानिचन सूत्राणि तत्र नयति सूत्राणि नाम पाणिनेः सूत्राणि इति नास्ति सूत्राणि नाम पटस्य आधारभूतानि यानि सूत्राणि एवम् अस्य सूत्रस्य शाटकं वया इति सः पश्यति यदि शाटकः न वातव्यः वाक्यं कथमस्ति अस्य सूत्रस्य शाटकं वया इति सः श्रोता नाम तन्तुवायः आलोचयति यदि शाटकः न वातव्यः अथ वातव्यः न शाटकः किन्तु अयं किं वदति शाटकः इति वदति वातव्यश्च इति वदति इदं विप्रतिषिद्धम् ओ भाविनी खलु अस्य संज्ञा अभिप्रेत सः मन्ये वातव्यः यस्मिन् उते शाटकः इत्येतद् भवति इति इदानीं सूत्ररूपेण यः पदार्थः वर्तते एतस्मिन् पदार्थे नाम सूत्ररूपे पदार्थे उते शाटकः इत्येतद् भवति नाम शाटक इत्येतत् संज्ञां भजते तन्मया कर्तव्यम् इति सः जानाति एवम् इह अपि सः यणः स्थाने भवति यस्य अभिनिर्वृत्तस्य संप्रसारणम् इत्येषा संज्ञा भविष्यति इति अथवा पुनरपि समाधानानन्तरम् इजादिप्रवृत्तिः यजादिप्रवृत्तिश्चैव हि लोके लक्ष्यते यजाद्युपदेशात् इजादिनिवृत्तिः प्रसक्ता प्रयुञ्जते च पुनर्लोकाः इष्टम् उक्तम् इति ते मन्यामहे
अस्य यणः स्थाने इमम् इकं प्रयुञ्जते इति तत्र असाध्वभिमतस्य शास्त्रेण साधुत्वम् अन्वाख्यायते किति साधुर्भवति ङिति साधुर्भवति कोऽर्थः इति चेत् वर्णसंज्ञापक्षसमर्थनाय अन्यदिदं समाधानम् यजादीनां नाम यजदेवपूजासङ्गतिकरणदानेषु इत्यादीनां धातूनां क्वचित् यकारादिरूपं श्रूयते यथा यजति यजतः यजन्ति इति क्वचिच्च इकारादिरूपम् अस्ति यथा इयाज ईजतुः इत्यादि यजाद्युपदेशात् नाम भगवता पाणिना कथमुपदेशः कृतः यज देवपूजा संगतिकरणदानिश्चुपदेशात् इजादिनिवृत्तिः प्रसक्ता नाम तर्हि इयाज इष्टम् उक्तम् इत्यादि रूपाण्येव न सिद्ध्येयुः किन्तु लोके उभयं दृश्यते यजति इत्यस्ति इयाज इत्यस्ति एवं वपति इति वर्तते उवाप अतः यथा यजति इयाज संप्रसारणात् प्राक् असाधुत्वेन अभिमतानि यानि रूपाणि तेषां लिट्यभ्यासस्योभयेषां वचिस्वपि यजादीनाङ्किति इत्यादि सूत्रैः साधुत्वं प्रतिपाद्यते कथं साधुत्वम् इत्युक्ते यत्र कित् प्रत्ययः अस्ति अथवा ङित् प्रत्ययः अस्ति तत्र तु यणः स्थाने संप्रसारणम् इक् भवति यत्र तु तन्नास्ति तत्र तु यकारादिरूपमेव श्रूयते एवञ्च बुद्धिविपरिणामः अत्र नाम यजति यजतः यजन्ति इत्यत्र या यकारबुद्धिः इयाज इष्टम् इत्यादौ इकारबुद्धिः कर्तव्या इति बुद्धिविपरिणामः एव केवलम् अनया रीत्या अस्मिन् सप्तमे आह्निके एते अंशाः विचारिताः यथा अस्मिन् सूत्रे विचार्यमाणाः अंशाः एतत् पाठसम्बद्धः उपोद्घातः स्थूलतः सूत्रार्थविवरणं संप्रसारणसंज्ञा किं वाक्यस्य भवति उत वर्णस्य इति शङ्का त्रिभिः प्रमाणैः नाम वाक्यस्य संज्ञा इत्यत्रापि त्रीणि प्रमाणानि सन्ति वर्णस्य संज्ञा इत्यत्रापि त्रीणि प्रमाणानि सन्ति इति पक्षद्वयमपि अङ्गीकृतम् अस्मिन् अवसरे शाटकदृष्टान्तोपि लौकिकदृष्टान्तः प्रदर्शितः इत्येवमाद्याः अंशाः अत्र विस्तरेण विचारिताः इति शम्।